नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। यस्माज्जातं जगत्सर्वं यस्मिन्नेव प्रलीयते येनेदं धार्यते चैव तस्मै ज्ञानात्मने नमः। श्रीगुरुभ्यो नमः। इदानीं तैत्तिरीयोपनिषदः ब्रह्मानन्दवल्यां सोकामयत बहुस्यां प्रजा येति सतपोतप्यत सतपस्तप्त्वा इदं सर्वं असृजत यदिदं किञ्च तत्सृष्ट्वा तदेवानुप्राविशत् इति मन्त्रस्य अर्थः तत्र विव्रियमाणः वर्तते। तत्र सोकामयत इत्यत्र सः आत्मा पूर्वोक्तः यस्मात् आत्मनः आकाशादयः सम्भूताः तस्मात् आत्मनः सः आत्मा अकामयत इति उक्तम्। आप्तकामस्य अकामयत इति इच्छाकर्तृकत्वं कथं सम्भवति इति सन्देहः तत्र प्रकटितः। इदानीं कथं तर्हि तत्र अकामयत इति शब्दार्थः कः इति विचार्यमाणः अस्ति। सोकामयत बहुस्यां प्रजायेयेति इति मन्त्रः। तत्र भाष्यं सोकामयत सः आत्मा नाम पूर्वोक्तः आत्मा अत्र परामृश्यते। कः? यस्माद् आकाशः सम्भूतः। तत्र तस्माद्वा एतस्माद् आत्मना आकाशः सम्भूतः इत्यत्र आत्मशब्दस्य यः अर्थः स एव अत्र उच्यते। यस्माद् आकाशः सम्भूतः सः आत्मा अकामयत, कामितवान्, इच्छां प्रकटितवान् इत्यर्थः, इच्छां प्राप्तवान् इत्यर्थः। कथं? बहुस्यां प्रजायेय इति। इच्छायाः कश्चन आकारः भवति। मम इच्छा वर्तते किन्तु किं विषयिणी इच्छा इति न ज्ञायते इति न भवति कदापि। अर्थात् इच्छा सर्वदा ज्ञायते एव। अतएव तस्याः इच्छायाः अनन्तरं ज्ञानस्य च तत्र अज्ञातसत्ताकत्वं नास्ति इति उच्यते। यदा यदा इच्छा उत्पद्यते सविषयिणी इच्छा उत्पद्यते इति एकः नियमः। यदा इच्छा उत्पद्यते सा ज्ञाता सति नियमः। तथा च अत्र इच्छायाः कः आकारः इति चेदुच्यते इच्छा उत्पन्ना तस्य आत्मनः। तदेव उच्यते कथं? बहुस्यां, बहु नाम प्रभूतं, बहु प्रभूतं स्यां भवेयम्, अहं बहु भवेयम् इति इच्छा उत्पन्ना। इदानीं तस्य उपरि आशंका कथम् एकस्य अर्थान्तर अननुप्रवेशे बहुत्वं स्यादित्युच्यते। एकः एव खलु आत्मा, सदैव सौम्येदमग्रासीद् एकमेवाद्वितीयम्। तर्हि तादृशस्य एकस्य आत्मनः अर्थान्तर अननुप्रवेशः नाम वस्त्वन्तर अननुप्रवेशः, वस्त्वन्तरप्रवेशं विना कथं बहुत्वं वक्तुं शक्यते, बहुत्वं कथं सम्भवति इत्युच्यते प्रजायेय उत्पद्येय इति।
तथा च अत्र एकस्यैव आत्मनः बहुत्वं कथमिति चेत् उत्पत्तिद्वारा। कीदृश उत्पत्तिः? सापि अग्रे उत्पत्तिशब्दार्थः प्रजायेय इति शब्दार्थोऽपि अग्रे उच्यते। प्रजायेय इति, प्रजायेय नाम अहम् उत्पद्येय, बहु रूपेण उत्पद्येय इति। तर्हि उत्पत्तिर्नाम पूर्वं यः नासीत् तस्यैव खलु उत्पत्तिरुच्यते। तथा च उत्पद्यते इत्युक्ते प्रागभावः तस्य वक्तव्यः भवति। नित्यस्य आत्मनः प्रागभावः नेष्टः, कथं तर्हि उत्पत्तिः अस्य? तदानीमुच्यते न हि पुत्रोत्पत्त्या इव अर्थान्तरविषयं बहुभवनम्। कथं तर्हि? आत्मस्थ अनभिव्यक्तनामरूप अभिव्यक्त्या। अत्र न हि पुत्रोत्पत्त्या इव अर्थान्तरविषयम्। अर्थान्तरविषयं नाम तत्र भिन्नसत्ताक उत्पत्तिः अत्र भिन्नसत्ताक नाम तत्त्वान्तर उत्पत्तिर्नास्ति इत्यर्थः। पुत्रवत् यथा पितुः तद्भिन्नस्य पुत्रस्य उत्पत्तिर्भवति, तथा ब्रह्मभिन्नस्य कस्यचन उत्पत्तिर्भवति इति वा, अथवा ब्रह्म स्वस्मात् भिन्नं भवति इति वा नार्थः। न हि पुत्रोत्पत्त्या इव अर्थान्तरविषयं बहुभवनम्। कथं तर्हि इति कथमिदं सम्भवति इत्यर्थः। तदानीमुच्यते आत्मस्था अनभिव्यक्तनामरूप अभिव्यक्त्या। अर्थात् आत्मनि अनभिव्यक्त नामरूपाणि वर्तन्ते। पूर्वतनकल्पे इत्युक्ते यः कल्पः स कल्पपूर्वः इति न्यायेन इयं सृष्टिः अनादि। तर्हि अनादिकालात् एवमेव सृष्टिः स्थितिः प्रलयः अनुवर्तमानो वर्तते। तर्हि इदानीं सृष्टिः जायते इत्युक्ते ततः प्राक् प्रलयः जातः इत्यर्थः। तादृशप्रलयः ततः प्राक्क्षणे सृष्टिरासीत् इत्यर्थः। तस्यां सृष्टौ जीवाः आसन्, तथा च तत्र घटपटादयः आसन्, तेषां नाम च रूपं च आस्ताम्। सृष्टिर्नाम तदेव खलु, कार्यं नाम तदेव, नामरूपयोः व्याकरणं। तर्हि नामरूपयोः अभिव्यक्तिः पूर्वमासीत्, तदेव स्थितिकालः इत्युच्यते। तर्हि नामरूपयोः या अभिव्यक्तिः जायमाना आसीत् पूर्वं, तस्याः नाशः जातः इत्युक्ते नामरूपयोः अनभिव्यक्तिः जाता इत्यर्थः। सैव स्थितिः प्रलयावस्था इत्युच्यते। तर्हि अनभिव्यक्तरूपेण अथवा सूक्ष्मतां गच्छन्ति खलु कार्याणि। सूक्ष्मतां गच्छन्ति इत्यस्य कः आशयः? घटः यदा नश्यति तदानीं मृदात्मकत्वं प्राप्नोति, अर्थात् मृदि लीयते इत्युच्यते। मृदि किं लीयते इति चेत् घटस्य रूपं घटस्य नाम च लीयते। तर्हि इदानीं मृदि अनभिव्यक्तरूपेण नामरूपयोः तत्र अवस्था वर्तते इत्यर्थः। तथा च किं जातं? प्रलयावस्थायां स्वकारणे कार्यस्य नामरूपयोः लयः भवति। इदानीं किं जातं? प्रलयावस्था वर्तते। अस्याम् अवस्थायां कारणे सूक्ष्मरूपेण नामरूपयोः अवस्थानं वर्तते। तस्य इदानीम् अभिव्यक्तिः सम्पादनीया वर्तते, अर्थात् सूक्ष्मरूपेण वर्तते इत्यस्य अयमाशयः। तत्र अभिव्यक्तिः नास्ति इत्यर्थः। तर्हि अनभिव्यक्तरूपेण विद्यमानयोः नामरूपयोः अभिव्यक्तीकरणमेव सृष्टिः। अतः न तु अत्र तत्त्वान्तरस्य उत्पत्तिर्वा, यथा पितुः पुत्रः उत्पद्यते तथा वा, तथा सृष्टिः अथवा उत्पत्तिः नात्र विवक्षिता इत्याशयः। तदेव उच्यते कथं तर्हि आत्मस्थान इति अस्ति खलु, आत्मस्थान अभिव्यक्ति इति अस्ति वस्तुतः। तत्र कथं भवेत्? आत्मस्थ अन इति स्यात्, अना इति अस्ति, अनभिव्यक्तनामरूप अभिव्यक्त्या इति स्यात्, दीर्घः जातः अस्ति दोषः। तर्हि आत्मस्थ अनभिव्यक्तनामरूप अभिव्यक्त्या इति तत्र करेक्षन् कर्तव्यम्।
तर्हि आत्मनि विद्यमान पूर्वतनकल्पे यानि कार्याणि आसन् तानि कार्याणि इदानीम् अनभिव्यक्तरूपेण वर्तन्ते, तेषाम् अभिव्यक्तीकरणं कर्तव्यमस्ति। तादृश अभिव्यक्तीकरणमेव अत्र सृष्टिरिति उच्यते। यदा आत्मस्थे अनभिव्यक्ते नामरूपे व्याक्रियेते तदा नामरूपे आत्मस्वरूप अपरित्यागेनैव ब्रह्मणः अप्रविभक्तदेशकाले सर्वावस्थासु व्याक्रियेते तदा तन्नामरूपव्याकरणं ब्रह्मणो बहुभवनम्। तर्हि ब्रह्मणः बहुभवनं किं रूपम् इति अत्र इदानीं विचार्यमाणमस्ति। तत्र उच्यते यदा तस्य विवरणम् आत्मस्थे अनभिव्यक्ते नामरूपे व्याक्रियेते, अर्थात् आत्मनि विद्यमाने अनभिव्यक्ते नामरूपे पूर्वकल्पे विलीनतां गतयोः नामरूपयोः व्याकरणम् इत्यर्थः। अनभिव्यक्ते नामरूपे व्याक्रियेते यदा तदा नामरूपे आत्मस्वरूप अपरित्यागेनैव, अर्थात् आत्मनि इदानीं विद्यमानाः ते अतः आत्मस्वरूप अपरित्यागं विनैव तेषाम् अत्र अभिव्यक्तिर्भवति। किमर्थम् एवमुच्यते? यतः घटस्य अभिव्यक्तिर्भवति किन्तु आसीत्। तर्हि मृदभिन्नः घटः इदानीं नाम्ना रूपेण च यदा व्याक्रियते तदानीम् आत्मस्वरूपपरित्यागः तस्य भवति। परित्यागो नाम अत्र परिणामः इत्यर्थः। कश्चन परिणामः अत्र जायते। अतः अयञ्च परिणामवादः जगत्सृष्टिविषये अस्माभिः न स्वीक्रियते। अर्थात् जगत् परिणमते वा विवर्तते वा इति पृष्टे सति जगत् परिणमते इति साङ्ख्याः। कस्य परिणामः अयम् इति चेत् मूलप्रकृते अथवा प्रधानस्य परिणामः इति साङ्ख्याः। न तथा वयं स्वीकुर्मः। वयं तु वदामः चेतनस्य अत्र विवर्तः अयम् इति। तथा च विवर्तवादे स्थित्वा यदा पश्यामः तदानीं कीदृशी, तथा च इदानीम् उत्पत्ति नाम द्विविध उत्पत्तिः अस्माभिः स्वीकर्तुं शक्या। मृदः घटात्मना उत्पत्तिः अथवा मृदिविद्यमानघटस्य घटरूपेण आविर्भावः तत् परिणामः। तर्हि परिणामरूपा उत्पत्तिरेका। अनन्तरम् अपरत्र तावत् नाम शुक्तौ यदा रजतम् उत्पद्यते इति अस्माकं मतम्, अभिनवरजतम् उत्पद्यते, अभिनवसर्पः उत्पद्यते इति अस्माभिरुच्यते। प्रातिभासिकं नूतनं रजतं तत्र उत्पद्यते इति उच्यते। निर्वचनीयं प्रातिभासिकं नूतनं रजतं शुक्तौ उत्पद्यते इत्येव अस्माकं मतं। तर्हि तत्र उत्पत्तिर्नाम कीदृशी? न तु परिणामः। कुतः? यतः परिणामः इत्युक्ते समानसत्ताकः सः भवति, कारणसमानसत्ताकः परिणामः भवति, कारणविषमसत्ताकः विवर्तो भवति। कारणसमसत्ताकः इत्युक्ते कारणस्य अवयवाः एव कार्यरूपेण परिणमन्ते। तथा च यदा कार्यरूपेण परिणामः तदानीं ते अवयवाः इदानीं कार्यरूपेण परिणताः इति कृत्वा तत्र वस्तुतः परिणामो जातः। विवर्तस्थले तु तथा न। तत्र रजतरूपेण किं परिणमते? न तु शुक्तिः अपि तु शुक्त्यज्ञानम्। अतः शुक्ति अथवा शुक्त्यवच्छिन्न चैतन्यं यद्वर्तते अधिष्ठानं तस्य परिणामो नास्ति। तर्हि तथा च अधिष्ठानस्य परिणामं विनैव यत्र उत्पत्तिरुच्यते सा उत्पत्तिः विवर्तः इत्युच्यते। अतः कारणरूप अपरित्यागेनैव यत्र उत्पत्तिः सा उत्पत्तिरेव अत्र अस्माभिः स्वीक्रियते जगतः विषयेपि। तदेव उच्यते आत्मस्वरूप अपरित्यागेनैव इत्यर्थः। आत्मस्वरूप अपरित्यागेनैव ब्रह्मणः अप्रविभक्तदेशकाले, अर्थात् कारणभूततादात्म्येनैव इत्यर्थः। अप्रविभक्तदेशकाले नाम आत्मस्वरूप अपरित्यागेनैव नाम कारणभूतब्रह्मणः तादात्म्येनैव न ततः भेदेन इत्यर्थः। आत्मस्वरूप अपरित्यागेनैव ब्रह्मणः अप्रविभक्तदेशकाले, अर्थात् ब्रह्मणः सकाशात् अप्रविभक्तौ नाम
प्रविभागरहितौ विभागरहितौ देशकालौ ययोः इत्यर्थः। अप्रविभक्तदेशकाले सर्वावस्थासु व्याक्रियेते। तत्र सर्वावस्थासु इत्युक्ते काश्चन अवस्थाः वर्तन्ते कार्यस्य। कथं तत्र जगतः अवस्था चतुष्टयं वा वक्तुं शक्यं। प्रथमं तावत् तन्मात्रावस्था, भूतानां सूक्ष्मावस्था, तदेव तन्मात्रावस्था इत्युच्यते। तन्मात्राण्येव स्थूलभूतानि पञ्चीकृतानि भवन्ति। नाम पञ्चीकरणद्वारा तन्मात्राणां स्थूलीकरणं, तद्भोगाय पुनर्भोग्य भोगायतनजन्मने पञ्चीकरोति भगवान् प्रत्येकं वियदादिकम् इति पञ्चदश्याम्। तथा च भोग्यत्वसम्पादनाय, जीवस्य भोग्यत्वसम्पादनाय तत्र कार्येषु नाम तन्मात्राणां पञ्चीकरणद्वारा सर्वेषु भूतेषु सर्वेषां भूतानाम् अंशस्य मेलनेन तन्मात्राणां स्थौल्यं सम्पाद्यते। तथा च सा अवस्था भवति स्थूलभूतावस्था। तथा च तन्मात्रावस्था इति एकावस्था, स्थूलभूतावस्था इति द्वितीयावस्था। ततः परं ब्रह्माण्डस्य जनिः भवति। तेभ्यः स्थूलपञ्चभूतेभ्यः ब्रह्माण्डस्य सृष्टिः, तदेव अण्डावस्था इत्युच्यते। ततः परं तादृशब्रह्माण्डे 14 भुवनानां सृष्टिः भवति। ततः परं तत्र नैके विकाराः उत्पद्यन्ते घटपटादयः। तेषां सर्वेषामपि तदन्तर्वर्ती विकारावस्था इति चतुर्थी अवस्था उच्यते। इत्येवं रूपेण कार्यगताः एताः अवस्थाः। तथा च सर्वावस्था शब्देन एतासु सर्वासु अवस्थासु इत्यर्थः। तदेव उच्यते अप्रविभक्तदेशकाले नाम तादात्म्यापन्नाः सन्त एव सर्वासु अवस्थासु पूर्वोक्तप्रकारेण तन्मात्रावस्था, स्थूलभूतावस्था, अण्डावस्था, अण्डान्तरवर्ति विकारावस्था इति सर्वासु अवस्थासु व्याक्रियेते। तदा तन्नामरूपव्याकरणं ब्रह्मणो बहुभवनम्। एवं रूपेण सर्वासु अवस्थासु यदा नामरूपयोः व्याकरणं भवति तादृशनामरूपव्याकरणम् अथवा अभिव्यक्तिरेव। नाम अभिव्यक्तिर्नाम कीदृशी अभिव्यक्तिः? कारणस्वरूप अव्यतिरेकेणैव अभिव्यक्तिः नामरूपयोः। तदेव ब्रह्मणः बहुभवनम् इत्युच्यते, न तु स्वरूपपरित्यागपुरस्सरं बहुभवनम् अत्र। अतः अत्र यदा एवं रूपेण उत्पत्तिर्भवति तथापि परिणामस्तु न भवति कारणे। तथा च कारणे परिणामं विनैव विकारं विनैव उत्पत्तिः अत्र उच्यते। तादृश उत्पत्तिः एव अत्र बहुभवनं, न तु उत्पद्येय। नाम तत्र उत्पद्येय इत्यत्र विद्यमाना उत्पत्तिः एवं रूपा अस्ति इत्यतः भेदो वर्तते। तथा च बहुस्यां प्रजायेय इत्यत्र एकस्यापि परमात्मनः एवं रूपेण बहुभवनं संभवति। न अन्यथा नाम निरवयवस्य ब्रह्मणः बहुत्वापत्तिः उपपद्यते अल्पत्वं वा न उपपद्यते इत्यर्थः। अन्यथा नाम यदि एवं रूपेण विवर्तः न स्वीक्रियते तर्हि परिणामः स्वीकर्तव्यः भवति। परिणामस्तु सावयवस्यैव भवति। ब्रह्म एकमिति कृत्वा निरवयवम् इति कृत्वा निरवयवस्य ब्रह्मणः बहुत्वापत्तिः अन्यथा न संभवति। नोपपद्यते अल्पत्वं वा बहुत्वं वा अल्पत्वं वा तस्य नोपपद्यते निरवयवत्वादेव। यथा आकाशस्य अल्पत्वं बहुत्वं च वस्तुन्तरकृतमेव। अर्थात् आकाशः अपि बहु भवति। कथं बहु भवति? नानाविध उपाधिप्रवेशेन आकाशः बहु भवति। तत्र प्रवेशः इत्युक्तं। प्रवेशः नाम किं रूपः? आकाशः प्रविष्ट एव। प्रविष्टः सन्नपि यदा उपाधीनां सृष्टिः तदानीं तस्मिन् उपाधावपि आकाशस्य उपलब्धिरस्ति इति कृत्वा तदेव प्रवेशः इत्युच्यते। तथा च आकाशः उपलभ्यते। कुत्र उपलभ्यते? घटरूप उपाधौ उपलभ्यते, पटरूप उपाधौ उपलभ्यते। अत एव तत्तदुपाधि तादात्म्येन तस्य व्यवहारः भवति, तदेव तस्य बहुत्वं। वस्तुतः आकाशः न बहु, आकाशस्तु एक एव,
एकः चेदपि आकाशः यथा घटरूप उपाधिना संयुक्तः सन् घटाकाशः इति पटोपाधिना तत्र संयुक्तः सन् पटाकाश इति बहुत्वं प्राप्नोति किन्तु आकाशस्य न कोऽपि परिणामः तद्वदेव ब्रह्मणः अपि एकोऽपि सन् बहु इव भवति यथा आकाशस्य अल्पत्वं बहुत्वं च वस्तुन्तरकृतमेव वस्तुन्तरं नाम अत्र उपाधिकृतमेव इत्यर्थः अतः तद्द्वारेणैव आत्मा बहु भवति तद्द्वारा नाम उपाधिद्वारा इत्यर्थः तथा च उपाधिद्वारा एव परिणामितया बहुत्व असम्भवात् तत्र स्व अध्यस्तनामरूपद्वारेणैव अध्यासद्वारा इत्यर्थः विवर्तद्वारा इत्यर्थः तथा च परिणामस्तु न सम्भवति अतः आरोपद्वारा अथवा अध्यासद्वारा अध्यासो नाम अध्यारोपः अध्यारोपद्वारा तत्र आत्मनः बहुत्वं सम्भवति परिणामित्वं तु न सम्भवति अतः अध्यस्तनामरूपद्वारेणैव आत्मनः बहुत्वम् ईशितव्यम् इत्यर्थः अतः तद्वारेणैव आत्मा बहु भवति न हि आत्मनः अन्यदनात्मभूतं तत् प्रयुभक्तदेशकालं सूक्ष्मं व्यवहितं विद्वा वस्तु विद्यते नाम तद्विरुद्धस्य निराकरणं क्रियते आत्मनः बहुत्वम् एवं रूपेण परिणामितया बहुत्वं भवतु इति वक्तुं न शक्यते कुतः न हि आत्मनः अन्यद् अनात्मभूतं तत् प्रयुभक्तदेशकालं वर्तते अर्थात् अप्रयुभक्तदेशकालम् इति पूर्वमुक्तं तस्य विवरणं क्रियते इदानीं तत्र आत्मनः अन्यद् अनात्मभूतं नास्ति खलु आत्मभिन्नं किञ्चित् नास्ति यदि अस्ति तदानीं देशकालव्यवहितत्वेन वा देशकालप्रयुभक्तत्वेन रूपेण वा सम्भवति स्म किन्तु आत्मभिन्नं नाम किम् अनात्मा इत्यर्थः तर्हि अनात्मा एव नास्ति इति कृत्वा न हि आत्मनः अन्यद् अनात्मभूतं तत् प्रयुभक्तदेशकालं किञ्चित् अनात्मा वस्तु अस्ति इति तु नास्ति सूक्ष्मं व्यवहितं विप्रकृष्टं भूतं भवद् भविष्यद् ब्रह्मभिन्नं किञ्चिदस्ति इति न अत एव तस्य प्रविभक्तदेशकालत्वं न सम्भवति कल्पितस्य जगतः अधिष्ठानब्रह्म तादात्म्यं वर्तते इति कृत्वैव इत्यर्थः विवहितं विप्रकृष्टं भूतं भवद्भविष्यद्वा वर्तते इत्यत्र अर्थात् ब्रह्म भिन्नं किञ्चित् कथं सम्भवति इति प्रश्नः कुतः ब्रह्म भिन्नं चेत् तत् कुत्र कल्पितम् इति प्रश्नस्य उत्तरं वक्तव्यं भवति ब्रह्म भिन्नं चेत् कुत्र वर्तते किं तदा कः तदा तस्य आश्रयः कुतः ब्रह्मैव सर्वात्मरूपं वर्तते सर्वस्य आश्रयं वर्तते इति कृत्वा ब्रह्म भिन्नं किञ्चित् न श्रूयते इत्यतः कुत्र अध्यस्तं तत् स्यात् शून्यमेव इति वक्तव्यं स्यात् शून्यस्य अधिष्ठानत्वं न सम्भवति तथा च सत्यस्यैव अधिष्ठानत्वं सम्भवति इति कृत्वा ब्रह्मभिन्नस्य तत्र अनात्मनः अविद्यमानत्वादेव किञ्चित् अधिष्ठानं नोपलभ्यते अत एव तस्मिन् कस्यचन आरोपोऽपि न सम्भवति अतः तद्व्यवहितं विप्रकृष्टं भूतं भविष्यद्वा वस्तु न विद्यते अतः नामरूपे सर्वावस्थे ब्रह्मणैव आत्मवति तथा च नामरूपे सर्वावस्थे सर्वासु अवस्थासु पूर्वोक्त चतुर्विध अवस्थास्वपि नामरूपे ब्रह्मणैव आत्मवति अर्थात् ब्रह्मणा एव आत्मवती नामरूपे इत्यर्थः सप्रकाशस्य तत्र ब्रह्मसत्तया एव सत्तावती इत्यर्थः आत्मवती इत्युक्ते ब्रह्म वर्तते ब्रह्म सद्रूपं ब्रह्म कारणं सर्वेषाम् इति कृत्वा कार्ये अपि अनुवर्तमाना या सत्ता सा सत्ता कारणस्यैव सत्ता वर्तते न तु स्वातन्त्र्येण कार्यस्य काचित् सत्ता वर्तते अर्थात् शुक्तौ रजतम् आरोपितं तथा च रजतम् अस्तीति व्यवहारः कथमागतः यतः रजतं नास्त्येव तर्हि नास्त्येव रजतं तस्मिन् रजते तावत् अस्तीति व्यवहारः कथमागतः सत्ता रजतस्य कथमागता इति चेत् स्वकारणादागता तर्हि सा सत्ता कुत्र वर्तते रजतस्य निषेधानन्तरं सा सत्ता कुत्र लीयते
स्वकारणे लीयते। तथा च शुक्त्यवच्छिन्न चैतन्ये विद्यमाना या सत्ता सा सत्ता आरोपिते रजते आरोप्यते। एवञ्च सर्वत्रापि घटो अस्ति पटो अस्ति इत्यादि न केवलं प्रातिभासिकपदार्थेषु अपि तु व्यावहारिकपदार्थेषु अपि सर्वत्र आकाशो वर्तते। नाम आकाशो अस्ति, वायुरस्ति, तेजः अस्ति, जलमस्ति, पृथिवी अस्ति इति सर्वत्रापि पञ्चसु भूतेष्वपि अस्तित्वव्यवहारः यः वर्तते सा सत्ता तत्र दृश्यमाना अनुभूयमाना सा सत्ता ब्रह्मसत्ता एव। ब्रह्मणः सत्तया एव सर्वे सत्तावन्तः, सर्वे आत्मवन्तः, सर्वे अस्तित्वेन ज्ञायमानाः वर्तन्ते। नो चेत् यदि ब्रह्मसत्ता यदि न स्यात् तर्हि तत्र आरोपोऽपि न स्यात् इति कृत्वा घटपटादिषु अस्तित्वबुद्धिरपि न स्यात्, तेषाम् अस्तित्वमेव न स्यात्। अतः अन्ततो गत्वा तेषां निषेधः क्रियते एव, तेषां ब्रह्मरूपत्वमेव उच्यते इत्यतः सा सत्ता अनुगतसत्ता पृथक् सत्ता परिकल्पने मानाभावात् कारणगतसत्ता एव कार्ये सर्वत्र अनुगच्छति इति स्वीकर्तव्यं भवति। एतेन किं ज्ञायते? घटपटादिषु अनुभूयमाना सत्ता कारणस्य ब्रह्मणः एव सत्ता इति ज्ञायते। अतः नामरूपे सर्वावस्थे, नामरूपे नाम सर्वविधकार्याणि अत्र गृहीतानि सन्ति, तादृशनामरूपे सर्वावस्थे ब्रह्मणैव आत्मवति। नाम ब्रह्मसत्ता अनुविद्धतया एव एते सर्वेपि अनुभूयन्ते। अतः ब्रह्मसत्तया एव एते सत्तावन्तः, अस्तित्वेन ज्ञायमानाः। न ब्रह्म तदात्मकम्। एवं कारणस्य सत्ता कार्ये अनुवर्तते, न तु कार्यसत्ता कारणे। अतः कारणेन कार्याणि आत्मवन्ति भवन्ति, न तु कार्येभ्यः कारणम्। न ब्रह्म तदात्मकं कार्यात्मकं तन्न ब्रह्म। ते तत्प्रत्याख्याने नस्त एवेति तदात्मके उच्यते। अर्थात् स्वप्रकाशं ब्रह्म, अतः स्वप्रकाशस्य ब्रह्मणः तत्र नामरूपात्मके जगति तत्र अध्यासः तत्सत्तया सत्तावत्वे स्वीकृते। अर्थात् जगति ब्रह्म आरोपितं, जगति विद्यमानसत्ता ब्रह्मसत्ता इति यदि उच्यते, नाम विपरीतं यदि उच्यते, इदानीं किमुक्तं? ब्रह्मसत्तया एव सर्वेपि पदार्थाः, नाम सर्वेपि आत्मवन्तः वर्तन्ते, सर्वत्र अनुभूयमाना सत्ता ब्रह्मसत्ता एव इति उक्तं। यदि तद्विपरीतम् उच्यते, अर्थात् घटपटादिषु विद्यमाना सत्ता, जगति विद्यमाना या सत्ता सा सत्ता एव ब्रह्मसत्ता, तथा च जगत्सत्ता आधारेणैव ब्रह्मणि सत्त्वमागतम् इति यदि उच्येत, तदानीं किं स्यात्? जगतः निषेधः श्रुत्या श्रूयते, नेह नानास्ति किञ्चन इति, तदानीं ब्रह्मणः अपि शून्यात्मकत्वं स्यात्, ब्रह्मणः अपि निषेधः स्यात्। कुतः? ब्रह्मनिष्ठसत्ता या वर्तते, ब्रह्मरूपा सत्ता या वर्तते, सा सत्ता इदानीं जगतः सत्ता इति पक्षः, तस्मिन् पक्षे तावत् तेषां निषेधेन ते तत्प्रत्याख्याने, ते नामरूपे तत्प्रत्याख्याने नस्तः। तयोः निषेधस्तु वर्तते। किमिति? मृत्तिकेत्येव सत्यम् इत्यनेन, तथा च वाचारम्भणं विकारो नामधेयम्। मृत्तिकेत्येव सत्यमित्यन्न कारणस्यैव सत्यत्वमुच्यते, न तु नामरूपयोस्तु निषेधः क्रियते, नेह नानास्ति किञ्चन अतोऽन्यदार्थम् इत्यादि श्रुत्या। तथा च तेषां प्रत्याख्यानं यदा कृतं, प्रत्याख्यानं नाम निषेधः, तथा च नामरूपयोः निषेधे सति नस्त एवेति, तदानीं नामरूपयोः सत्ता एव न भवति इति कृत्वा तदात्मके उच्येते। ताभ्यां च उपाधिभ्यां ज्ञातृज्ञेय ज्ञानशब्दार्थादि सर्वसंव्यवहारभाग् ब्रह्म। तत्र स्वप्रकाशस्य ब्रह्मणः नामरूपात्मके जगति अध्यस्तत्वेन तत्सत्तया सत्तावत्वे स्वीकृते सति जगदान्ध्यं प्रसज्येत। अर्थात् स्वप्रकाशस्वरूपं स्वप्रकाशस्वरूपस्य ब्रह्मणः एव सत्तया जगत् सत्तावत् वर्तते इति स्वीकर्तव्यं। नो चेत् जगदचेतनमिति कृत्वा जगदान्ध्यप्रसङ्गः स्यात्। जगतः स्वतः प्रकाशात्मकत्व अभावात् अध्यस्तस्य जडत्वनियमेन ब्रह्मणोऽपि स्वप्रकाशत्व असम्भवाच्च। यदि ब्रह्मणः एव जगति आरोपितत्वं यदि स्वीक्रियते, आरोपितस्य पदार्थस्य अचेतनत्वम् इति कृत्वा अथवा अस्वप्रकाशत्वम् इति कृत्वा समग्रस्य जगतः आन्ध्यप्रसङ्गः स्यात्। तस्मात् ब्रह्म नामरूपसत्तया सत्तावन् न भवति। अर्थात् नामरूपयोः विद्यमानसत्तातः ब्रह्मणः सत्ता प्राप्ता इति वक्तुं न शक्यते। तथा च ब्रह्मणैव आत्मवन्ति एतानि सर्वाणि इत्यर्थः।
तत्प्रत्याख्याने नाम यदि नामरूपयोः निषेधः क्रियते तदानीं तत्प्रत्याख्याने नाम इदानीं ब्रह्मणः प्रत्याख्यानमिति जातं। तथा च ब्रह्मप्रत्याख्याने ब्रह्मसत्ता नाम ब्रह्मसत्तां विना इत्यर्थः। ब्रह्मसत्तां विना ते नामरूपे नस्त एवेति कृत्वा यदि ब्रह्मणः यदि निषेधः कर्तव्यः तथा च निषेधः कुतः कर्तव्यः यतः तत्र विद्यमाना सत्ता अन्यनिष्ठा सत्ता इति इदानीं पक्षः तदानीम् अस्य निराकरणं कर्तव्यं। किन्तु यदि ब्रह्मणः एव निषेधः क्रियते चेत् अधिष्ठानस्यैव अभावात् अन्येषां सर्वेषामपि अभावप्रसङ्गः तथा च ते नामरूपे नस्त एवेति कृत्वा ते तदात्मके ब्रह्मात्मके उच्येते। अर्थात् यद्विना यन्न तिष्ठति तद्रूपम् इति व्याप्तिः वक्तुं शक्या। यद्विना यन्न तिष्ठति ब्रह्म विना अन्यन्न तिष्ठति। चैतन्यं विना आधारं विना अधिष्ठानं विना आरोपितस्य तत्र वर्तमानत्वं न सम्भवति इति कृत्वा ब्रह्मणः यदि निषेधः क्रियेत तर्हि यापि निषेधः नाम तत्र अवर्तमानत्वं स्यात्। एतेन किं ज्ञायते ब्रह्मणः निषेधे नाम ब्रह्म विना तद् न भवितुमर्हति इत्युक्ते ब्रह्मव्यतिरेकेण तेषाम् अभावः इत्युक्तं भवति। यद्व्यतिरेकेण यस्य अभावः तत्तत्र परिकल्पितम् इति व्याप्त्या सर्वेषामपि जगद्वस्तूनाम् अथवा जगति विद्यमानानां सर्वेषामपि पदार्थानां ब्रह्मव्यतिरेकेण अभावः इत्यतः तेषां ब्रह्मणि परिकल्पितत्वं सिद्ध्यति, ब्रह्मणि आरोपितत्वं सिद्ध्यति। अतः आरोपस्तु ब्रह्मणि आरोपः जगद्वस्तुना न तु जगति ब्रह्मणः आरोपः इत्यर्थः। तथा च ताभ्यां च उपादिभ्यां ज्ञातृज्ञेय ज्ञान शब्दार्थादि सर्वसंव्यवहारभाग् ब्रह्म। ताभ्याम् इत्युक्ते अत्र इदानीं नामरूपयोः ग्रहणं कृतं। नामरूप इति शब्दाभ्यामेव तत्र समग्रस्यापि जगतः परिग्रहः कृतः। ताभ्यां च उपादिभ्यां ज्ञातृज्ञेय ज्ञान शब्द एते सर्वेपि व्यवहाराः भवन्ति। कथं भवन्ति? ताभ्यां च उपादिभ्याम् अर्थात् नामरूप रूपया यः उपाधिर्वर्तते ताभ्याम् उपादिभ्यामेव ब्रह्मणि एते सर्वेपि व्यवहाराः भवन्ति। तत्र टीकायाम् एतस्य विवरणं कृतं। कथमिति चेत् ज्ञातृत्वं ब्रह्मणि यद्व्यवह्रियते तत् कथमिति चेत् भाग् भवति। यदा ब्रह्म बुद्धिरूप उपाधिना विशिष्टं भवति तदानीं ज्ञातृब्रह्म भवति। अतः ब्रह्मणि ज्ञातृत्वव्यवहारः भवति। अनन्तरं ब्रह्मज्ञानम् इत्यपि व्यवहारः भवति, नाम ब्रह्मणि ज्ञानत्वव्यवहारः भवति। तत् कथम् इति चेत् बुद्धिवृत्ति उपाधिकं यदा भवति ब्रह्म तदा नाम मनोवृत्त्युपाधिकं यदा भवति ब्रह्म तदानीं ब्रह्मणि ज्ञानमिति व्यवहारः भवति। पूर्वमुक्तं वृत्त्यात्मकं ज्ञानमिति तादृशव्यवहारः ब्रह्मणि भवति। अनन्तरं ज्ञातृज्ञेय ज्ञेयं नाम यदा तत्र विषयाणां तत्र विषयोपाधिकं यदा ब्रह्म भवति तदानीं ब्रह्म ज्ञेयम् इति ज्ञेयव्यवहारभाग् भवति। अनन्तरं नामोपाधिकं ब्रह्म शब्दव्यवहारभाग् भवति। अनन्तरं सामान्यतो जडोपाधिकं ब्रह्म अर्थव्यवहारभाग् भवति। इत्येवं रूपेण तत्तदुपाधि द्वारा ब्रह्मणि तत्तद्व्यवहारः भवति। अतः ताभ्यां च उपादिभ्यां ज्ञातृज्ञेय ज्ञान शब्दार्थादि सर्वसंव्यवहारभाग् भवति। वस्तुतः व्यवहारातीतं ब्रह्म तथापि उपाधिद्वारा तत्र ब्रह्मणि एतादृशव्यवहारः सम्भवति। सः आत्मा एवं कामः। एतावता किं प्रतिपादितं? ब्रह्मणः तत्र कामितत्वं कथं, नाम इच्छाकर्तृत्वं कथम् इति व्यवस्थापितं। ततः परं ब्रह्मणः बहुभवनम्, एकस्य ब्रह्मणः बहुत्वं विरुद्धम् इति आशङ्कायाः निवारणमपि कृतम्। इदानीम् अनन्तरं किं कृतं? ब्रह्म अकामयत, सः आत्मा एवं कामः सन् तपो अतप्यत, तपसः आचरणं कृतवत्, तपः अतप्यत। तप इति ज्ञानमुच्यते। अत्र तपः इत्युक्ते यथा इदानीं लौकिकव्यवहारे तपः नाम तत्र दैहिकपरिश्रमः भवति, न तथा अत्र वक्तुं शक्यते, यतः ब्रह्मणः अवयवाभावात्। तथा च अत्र
लौकिकप्रसिद्धं तपः अत्र नोच्यते अपि तु अत्र ज्ञानमुच्यते आलोचनात्मकं तपः उच्यते तत्र तप आलोचने इत्यपि धातुः तत्र व्याकरणे उच्यते तथा च तप आलोचने इति धातुना निष्पन्नः तपः इति शब्दः तत्र आलोचनात्मकज्ञानमत्र प्रतिपादयति इत्यर्थः तप इति ज्ञानमुच्यते तथा च श्रुत्यन्तरमपि प्रदर्शयन्ति यस्य ज्ञानमयं तपः मयट् प्रत्ययेन विकारः इत्यर्थः ज्ञानविकाररूपः आलोचनात्मकं तपः इत्यर्थः यस्य ज्ञानमयं तपः इति श्रुत्यन्तरात् आप्तकामत्वाच्च अर्थात् तत्र तपः अतप्यत इत्यनेन तत्र आप्तकामत्वाच्च इतरस्य असम्भवः एव तापसः अन्यविधतपांसि किमर्थम् आचर्यन्ते किञ्चित् फलमुद्दिश्य तर्हि फलं तु अनेन ब्रह्मणा न प्राप्तुमिष्टं कुतः आप्तकामत्वादेव अनाप्तकामस्यैव इच्छा उत्पद्यते आप्तकामस्य तु आप्तकामस्य का स्पृहा इत्युक्तप्रकारेण तस्य स्पृहा एव न सम्भवति इत्यतः अन्यविधतपांसि अत्र न विवक्षितानि भवन्ति तथा च तत्तपः अतप्यत तप्तवान् आत्मा आलोचितवान् चिन्तितवान् तपः तप्तवान् किं विषयकं तपः यतः आलोचनमपि सविषयकं भवति यथा इच्छा सविषयिणी ज्ञानमपि सविषयकमेव भवति अत्र तावत् ज्ञानमिति उक्तत्वात् तप इति शब्देन ज्ञानमिति उक्तत्वात् किं विषयकं ज्ञानं सृज्यमानजगद्रचनादिविषयम् आलोचनाम् अकरोत् तथा च आलोचनात्मकं ज्ञानमिदम् इति पूर्वमुक्तम् किं विषयकम् आलोचनं सृज्यमानजगद्रचनादिविषयम् अग्रे मया एतादृशं जगत् स्रष्टव्यं वर्तते इति तद्विषयकज्ञानं कुतः एवं चिन्तनीयं भवति सर्वत्र उपनिषत्सु यत्र यत्र सृष्टिरुच्यते तत्र सर्वत्रापि ईक्षणपूर्वकसृष्टिरेव प्रतिपाद्यते तदैक्षत बहुस्यां प्रजायेय एवमेव तत्र सोकामयत बहुस्यां प्रजायेय इत्यादि रूपेण सर्वत्रापि ईक्षणं चिन्तनं ज्ञानं ज्ञानपूर्वकमेव सृष्टिकार्यं प्रतिपाद्यते कुतः एवमिति चेत् अयं नियमः लोकेऽपि वर्तते कश्चन कर्ता किञ्चित् कार्यं कर्तुम् उद्युक्तः यदि वर्तते तर्हि सः कार्ये कथं प्रवर्तते इति चेत् प्रथमं तद्विषयकज्ञानं तस्य स्यात् अनन्तरं तद्विषयक इच्छा स्यात् ततः परमेव तस्य प्रवृत्तिर्भवति तथा च मनसि पूर्वं सः आकलयति इदं कार्यं मया एतदर्थम् एतावत् एवं रूपेण कर्तव्यम् इत्येवं रूपेण सः पूर्वमेव मनसि आकलय्य ततः परं सः तत्र बहिः तस्य अभिव्यक्तिं सम्पादयति अतः पूर्वं मनोवृत्तिरूपेण विद्यमानस्य बहिस्थत्वं सम्पादयति स्थूलत्वं सम्पादयति तदेव कार्यं कृतिः इति उच्यते अतः बुद्धिस्थं सः यथा बहिः तस्य एकः आकारः भवति तद्वत् सः यदा करोति नाम कुलालः पूर्वं घटस्य निर्माणात् प्रागेव स्वमनसि घटस्य सृष्टिं करोति ततः परं सः बहिः निर्माति तथा च सङ्कल्पपुरस्सरमेव सर्वेपि कार्ये रताः भवन्ति प्रवृत्ताः भवन्ति इत्यतः एवं रूपेण दृष्टत्वात् ब्रह्मणः अपि एवं रूपेणैव प्रवृत्तिः तथा च पूर्वम् अग्रे स्रष्टव्य जगतः विषयक आलोचनं कृत्वा ततः परं तस्य प्रवृत्तिः तथा च ज्ञानम् इच्छा प्रवृत्तिः तदेव प्रदर्शयितुं श्रुत्यात्र ईक्षणं प्रतिपाद्यते तेन अस्माभिः ज्ञायते अचेतनजगत्कारणत्ववादः निस्सारः इति कुतः सर्वत्रापि यदि अचेतनमेव जगत्कारणं स्यात् यथा सांख्यैः अचेतनं प्रधानं जगत्कारणम् इत्युच्यते एवमेव नैयायिकैः अचेतनाः परमाणवः तादृशपरमाणुभ्यः जगदिदम् आरभ्यते इति आरम्भवादः नैयायिकैः स्वीक्रियते एते सर्वेऽपि वादाः निरस्ताः भवन्ति एतादृश ईक्षणेनैव कुतः अचेतनं चेद्यदि कारणम् ईक्षणं तस्य न स्यात् अत्र तु तादृशस्य कारणत्वम् उच्यते जगत्कारणत्वम् उच्यते श्रुत्या यच्च कारणम् ईक्षणसमर्थं स्यात् तथा च ईक्षणं तु चेतनकर्तृकमेव भवति इत्यतः चैतनं विना
जगदिदम् उत्पत्तुं न शक्यते इति ज्ञायते। तेन तत्र जगतः चेतनकारणत्वं ज्ञायते। तथा च अत्र तपः नाम आलोचनात्मकं तपः, आलोचनपुरस्सरमेव सङ्कल्पपुरस्सरमेव सर्वेऽपि कर्तारः स्वक्रियायां प्रवृत्ताः भवन्ति। अतः चेतनकर्तृकं जगदिदम् सृज्यमानजगद्रचनादिविषयम् आलोचनम् अकरोत् आत्मा इत्यर्थः। स एवमालोच्य तपस्तप्त्वा प्राणिकर्मादिनिमित्त अनुरूपमिदं सर्वं जगत् देशतः कालतः नाम्ना रूपेण च यथानुभवं सर्वैः प्राणिभिः सर्वावस्थैः अनुभूयमानम् असृजत सृष्टवान्। तर्हि सः किम् आलोचनं कृत्वा किमकरोत् इति चेत् सृष्टव्यजगद्विषयक आलोचनं प्रथमं करोति। कथम् आलोचनं? तस्य आलोचनस्य विषयः कः इति चेत् कस्य जीवस्य कीदृशं कर्म वर्तते, तस्य अनुभोग्यं यद्वर्तते, भोग्यं यद्वर्तते तत् कथं स्यात् इत्येवं रूपेण तत्तज्जीवकर्मानुसारम् अग्रे स्रष्टव्यजगद्विषयकचिन्तनं करोति। एतेन किं ज्ञायते? एतेन ईश्वरस्य रागद्वेषादिराहित्यं ज्ञायते। कुतः? तत्र जगतः सृष्टौ ईश्वरोऽपि न स्वतन्त्रः। यथा यैः जीवैः यादृशं कर्म आचरितं तत्कर्म अनुसारेणैव तेन ईश्वरेण अस्य जगतः सृष्टिः कर्तव्या भवति। एकेन यदि पुण्यं कृतं तर्हि पुण्यकर्मणः यत्फलं सुखं तदेव दातव्यं भवति। यदि अपुण्यं कृतं तर्हि अवश्यमेव दुःखं दातव्यं भवति। अत एव ईश्वरस्य वैषम्यं नैर्घृण्यं च दोषः तत्र नोत्पद्यते। इदं सर्वमपि तत्र अधिकरणेषु विचारितमेव। अतः सृज्यमानजगद्रचनादिविषयमालोचनम् अकरोत्। स किमपेक्ष्य जगत्सृजति? स्वार्थाय न, स्वस्य तु भोगः न वर्तते। तर्हि अग्रे स्रष्टव्यानां जीवानां यत् कर्म वर्तते पूर्वतनकल्पे कृतं कर्म तस्य अनुभवाय तदनुरूप जगत् सृजति। यस्य यादृशकर्मणः यादृशं फलं तत्फलप्राप्त्यर्थं यथा स्रष्टव्यं तथा सृजति इत्यर्थः। तथा च स एवम् आलोच्य तपस्तप्त्वा प्राणिकर्मादिनिमित्तानुरूपम् अर्थात् किञ्चित् निमित्तानुरूपतया सः सृजति, न तु स्वेच्छया। प्राणिकर्मादिनिमित्तानुरूपम् इदं सर्वं जगत् कथं सृजति? देशतः कालतः नाम्ना रूपेण च यथानुभवं सर्वैः प्राणिभिः, यथा सर्वे प्राणिनः अनुभवन्ति, यथा अनुभवगोचरः अयं प्रपञ्चः तद्वदेव सर्वावस्थैः, सर्वावस्था नाम कार्यस्य पूर्वोक्ताः याः अवस्थाः तादृश सर्वासु अवस्थासु अनुभूयमानम् असृजत। अर्थात् अत्र अवस्थाशब्देन अत्र स्वप्न जाग्रत् स्वप्न सुषुप्तिरपि स्वीकर्तुं शक्या। तथा च जाग्रदवस्थायां यथा अयं प्रपञ्च अनुभूयते स्वाप्नप्रपञ्चोऽपि वर्तते कश्चन, तादृश स्वाप्नप्रपञ्चेऽपि अस्माकं सूक्ष्मं कर्म अनुभूयते, स्वप्नेऽपि अस्माभिः सुखमनुभूयते दुःखञ्च अनुभूयते। अनयोः कारणं किमिति चेत् अस्माभिः मनसा वाचा कर्मणा वा कृतं यत् सूक्ष्मं कर्म तदेव स्वप्नादिषु अनुभूयते। तथा च स्वाप्नप्रपञ्चः अपि तत्र यद्यपि जीवेन निर्मीयते इत्युच्यते तथा च सर्वास्वपि अवस्थासु अनुभूयमानं यत् जगत् तद् ईश्वरकर्तृकमेव। अतः सर्वावस्थैः अनुभूयमानम् असृजत सृष्टवान्। तथा च एवं रूपेण इदानीं दृश्यमानं यत् जगत् सर्वासु अवस्थासु यथा अनुभूयते तथा च तादृश अनुभोग्यत्वं सम्पाद्य इदं जगत् असृजत ईश्वरः, सृष्टवान् इत्यर्थः। किं किं सृष्टवान्? यदिदं किञ्च यद्यदत्र वर्तते तत् सर्वं तदेव उच्यते अत्र सतपोतप्यत सतपस्तप्त्वा इदं सर्वम् असृजत। इदम् इति शब्देन प्रत्यक्षविषयत्वम् अत्र उच्यते। प्रत्यक्षेण अस्माभिः यथा अनुभूयते अयं प्रपञ्चः तत् सर्वं सृष्टवान्, इदं सर्वम् असृजत। यदिदं किञ्च यत्किञ्चित् अस्मिन् जगते वर्तते तत् सर्वं जगत् ईश्वरकर्तृकमेव। यदिदं किञ्च यत्किञ्च इदम् अविशिष्टम् तदिदं जगत् सृष्ट्वा किमकरोत् इत्युच्यते तदेव सृष्टं जगत् अनुप्राविशदिति। ततः परं किमकरोत्? प्रथमम् आलोचनमकरोत्। अहं बहु भवामीति ऐच्छत्, तथा इच्छायाः अनन्तरं किमकरोत्? जगत् सर्वं यदिदं किञ्च इदं सर्वम् असृजत। ततः परं
तत्सृष्ट्वा तदेवानुप्राविशत् ततः परं तेषु सर्वेषु कार्येषु अनुप्राविशत् प्रवेशं प्राप्नोत् तदेव सृष्टं जगत् अनुप्राविशत् इति तत्र एतच्चिन्त्यं कथमनुप्राविशदिति इतः परम् अनुप्राविशदित्यत्र श्रूयमाण यः प्रवेशः श्रूयमाणः यः प्रवेशः कार्ये कारणस्य यः प्रवेशः जगदिदं सृष्ट्वा ब्रह्म कार्ये प्राविशदिति यदुच्यते तत् तत्र प्रवेशश्रुतिः इति प्रसिद्धं वर्तते तथा च तत्सृष्ट्वा तदेवानुप्राविशत् इति तैत्तिरीयोपनिषदि एवमेव छान्दोग्योपनिषदपि श्रूयते तत्र सृष्टिप्रक्रियायां तत्र अनेन जीवेनात्मना अनुप्रविश्य नामरूपे व्याकरवाणी इति तथा च अनुप्रवेशः सर्वासु श्रुतिषु श्रुतः वर्तते अयं च अनुप्रवेशः कार्यस्य अथवा कार्ये कारणस्य अनुप्रवेशः कथं सम्भवति इति इदानीं दीर्घरूपेण अत्र विचारः क्रियते विस्तृततया अत्र विचारः प्रवर्तते किञ्चित् कालं वयं प्रवेशश्रुतिविचारमेव कुर्वन्तः भवेम तस्य आरम्भः तत्र इतच्चिन्त्यम् अत्र किञ्चित् चिन्तनीयं वर्तते किं तत् कथम् अनुप्राविशदिति श्रुतौ किं श्रुतं तदेव अनुप्राविशत् इत्युक्तम् ब्रह्मणः जगति प्रवेशः कथं सम्भवति इति किञ्चित् चिन्तनीयमस्ति किमर्थं तत्र चिन्ताविषयः उच्यते किं यः स्रष्टा सः तेनैव आत्मना अनुप्राविशत् उत अन्येन इति अत्र विकल्पद्वयं क्रियते ब्रह्म जगत् अनुप्राविशदित्युक्ते यः स्रष्टा आत्मा सः तेनैव आत्मना अनुप्राविशत् यथा नाम आत्मा एव सः अनुप्राविशद्वा अथवा अन्यरूपेण वा अन्येन अनुप्राविशद्वा इति प्रश्नः आत्मा स्वयमेव स्वेन रूपेणैव अनुप्राविशद्वा अथवा अन्येन रूपेण अनुप्राविशद्वा किं तावद्युक्तं त्वाप्रत्ययश्रवणात् यः स्रष्टा स एव अनुप्राविशदिति प्रथमकल्पं वदन्ति किं तावद्युक्तं त्वाप्रत्ययश्रवणात् नाम सर्वत्रापि त्वाप्रत्ययो वर्तते तत् सृष्ट्वा इत्यत्र त्वाप्रत्ययः त्वा ल्यप् इत्यादि प्रत्ययाः भवन्ति तत्र त्वाप्रत्ययः यत्र क्रियाद्वयम् एककर्तृकक्रियाद्वयं भवति तत्र प्रथम क्रियायाः त्वाप्रत्ययः भवति तथा च एतत् कृत्वा नाम फलं भुक्त्वा स्नानं करोति इत्येवं रूपेण क्त्वाप्रत्ययः प्रथमक्रियायाः भवति तत्र कश्चन क्रमः विवक्षितो भवति यत्र क्त्वाप्रत्ययः ल्यप्रत्ययः इत्यादीनां प्रयोगः भवति तत्र क्रमः विवक्षितो भवति तथा च अत्र क्त्वाप्रत्ययो अस्ति किमिति तत् सृष्ट्वा तदेव अनुप्राविशति तत् सृष्ट्वा इत्युक्ते अर्थः आत्मरूपेणैव सन् सः जगत् सृजति ततः परं तत् प्रविशति इत्युक्ते अर्थः स्वेनैव अनुप्राविशति इति ज्ञायते त्वाप्रत्ययश्रवणात् यः स्रष्टा स एव अनुप्राविशत् न तु अन्येन अनुप्राविशत् स्वयमेव अनुप्राविशत् स्वेन रूपेणैव अनुप्राविशत् इति ज्ञायते ननु न युक्तं मृद्वच्चेत् कारणं ब्रह्म तदात्मकत्वात् कार्यस्य तदुपरि प्रश्नः क्रियते किमिति इदानीं प्रथमकल्पः कः स्वेनैव अनुप्राविशत् आत्मा इति तदुपरि शङ्का न युक्तं ननु न युक्तं नाम अयं पक्षः न युक्तः स्वेनैव अनुप्राविशदिति न युक्तमिदं कुतः मृद्वच्चेत् कारणं ब्रह्म तदात्मकत्वात् कार्यस्य पश्यन्तु कारणं नाम कार्यं कारणात्मकं भवति तथा च कार्ये सर्वत्र अनुगतमेव भवति कारणं तर्हि मृद्वच्चेत् कारणम् अर्थात् उपादानकारणं यदि ब्रह्म जगतः निमित्तकारणं चेत् नास्ति दोषः यदि भवद्भिः ब्रह्म जगतः उपादानकारणमिति यदि विवक्षितमस्ति तर्हि अवश्यमेव भवद्भिः किं स्वीकर्तव्यं तत्र कार्यं कारणात्मा वर्तते इति स्वीकर्तव्यम् अतः कार्ये सर्वत्र कारणं व्याप्तमेव भवति अव्याप्तं चेत् कारणम् अनन्तरं कार्यं प्रविशति अथवा व्याप्नोति इति वा स्वीकर्तुं शक्यते पूर्वमेव व्याप्तं खलु ब्रह्म
सर्वत्र व्याप्तमस्ति, तर्हि वृद्धौ इति धातुः निरतिशयं महत्त्वमुच्यते। तर्हि अप्रविष्टदेशकालादयः न सन्ति ब्रह्मण, अतः ब्रह्म सर्वत्र व्याप्तमेव इति कृत्वा व्याप्तस्यैव ब्रह्मणः पुनः प्रवेशः कथं शक्यते? अतः प्रथमकल्पः न युक्तः। तदेव उच्यते मृद्वच्चेत् कारणं, मृद्वत् यदि ब्रह्म उपादानकारणम् इति यदि उच्येत तदानीं ब्रह्म तदात्मकत्वात् कार्यस्य, कार्यस्य तदात्मकत्वात् प्रवेशो न युक्तः। तदात्मकत्वात् नाम कोऽर्थः? कार्ये सर्वत्र व्याप्तमेव ब्रह्म इत्यर्थः। कारणमेव हि कार्यात्मना परिणतम् इत्यतः अप्रविष्टे इव कार्योत्पत्तेः ऊर्ध्वं पृथक् कारणस्य पुनः प्रवेशो अनुपपन्नः। मृद्वत् कारणं चेत् इति पूर्वमुक्तं, तस्य अयमपि आशयः भवति यदि परिणामी उपादानं ब्रह्म इत्यर्थः। यथा मृत् घटं प्रति परिणामी उपादानं, तद्वत् ब्रह्म यदि जगतः परिणाम्युपादानं स्यात् इति विवक्षा। तदानीमुच्यते तदेव विव्रियते कारणमेव हि कार्यात्मना मृदेव घटात्मना परिणतम् इत्यतः अप्रविष्टे इव कार्योत्पत्तेः ऊर्ध्वं, नाम पूर्वं कार्योत्पत्तेः प्राक् अप्रविष्टम् इव स्वीकृत्य ततः ऊर्ध्वं पृथक् कारणस्य पुनः प्रवेशः, तद्भिन्न कारणस्य पुनः प्रवेशो न युक्तः, नोपपन्नः। कुतः? पूर्वमेव प्रविष्टत्वात्। तत्र दृष्टान्तः उच्यते न हि घटपरिणामव्यतिरेकेण मृदः घटे प्रवेशोऽस्ति। घटः उत्पद्यते इत्यस्य कोऽर्थः? घटः मृदात्मा सन्नेव खलु घटः उत्पद्यते। मृद्व्यतिरेकेण प्रथमं घटः सृज्यते, ततः परं मृत् घटे अनुप्रविशति सर्वत्र इति तु नास्ति। अतः न हि घटपरिणामव्यतिरेकेण, तत्र क्त्वा प्रत्ययः श्रूयते ब्रह्मणः विषये, आत्मनः विषये। तर्हि इदं सर्वं सृष्ट्वा इत्यस्य कोऽर्थः? सृष्टिपर्यन्तम् इदं तन्न इत्यर्थः। तर्हि सृष्ट्यनन्तरं कार्यं प्राविशत् इति अर्थः स्वीकर्तव्यः। परिणाम्युपादानं चेत् ब्रह्म एवं न सम्भवति। कुतः? यथा तत्र क्षीरं सदैव दधि भवति, दधि भूत्वा अनन्तरं तत्र प्रविशति इत्यादिकं न, परिणामः खलु। तर्हि घटो भूत्वा घटे सर्वत्र मृत्तिका प्रविशति इति तु नास्ति। अतः न हि घटपरिणामव्यतिरेकेण मृदो घटे प्रवेशो वर्तते। यथा घटे चूर्णात्मना मृदः अनुप्रवेशः एवं अन्येन आत्मना नामरूपकार्ये अनुप्रवेशः आत्मनः इति चेत् श्रुत्यन्तराच्च अनेन जीवेन आत्मना अनुप्रविश्य इति। तत्र अन्यः किञ्चित् तत्र परिष्कारः क्रियते पूर्वपक्षिणा। किमिति? सत्यं तत्र मृद्वदुपादानकारणं चेत् न भवति। यथा घटे चूर्णात्मना मृदः अनुप्रवेशः, चूर्णः रजः कणः, तथा च चूर्णात्मना मृदः घटे अनुप्रवेशः भवितुमर्हति खलु। घटे रजांसि तत्र प्रविशन्ति, तद्वत् एवम् अन्येन आत्मना। इदानीम् अन्येन आत्मना इति विकल्पः। पूर्वं कः विकल्पः आसीत्? स्वेनात्मना, स्वेनैव स्वस्य रूपेणैव प्रवेशः इत्युक्तमासीत्। इदानीं तु अन्यरूपेण। यथा इदानीं मृत्तिका घटरूपेण परिणता, ततः परं रजः कणाः ये भवन्ति ते तत्र घटे अनुप्रविशन्ति। तथा च मृदैव रजोरूपं प्राप्य धूलिका कणः भवति खलु, तथा च तादृश रजः कणो रूपेण परिणाम्य तादृश अन्येन रूपेण घटं प्रविशति। इदं तु शक्यते खलु इति आशयः। यथा घटे चूर्णात्मना, चूर्ण इति शब्देन उच्यते, चूर्ण नाम रजः कणः, तथा चूर्णात्मना मृदः अनुप्रवेशः एवम् अन्येन आत्मना, एवमेव ब्रह्मणः अपि भवतु अन्येन आत्मना। कथं? नामरूपकार्ये अनुप्रवेशः आत्मनः इति चेत् तत्र किं प्रमाणं? तत्र उच्यते अस्मिन् विकल्पे तावत् अनेन जीवेनात्मना अनुप्रवेश्य इति स्वयं श्रुतिर्वदति। जीवरूपं प्राप्य अनुप्रविशति, न तु स्वेन रूपेण। अतः अन्येन रूपेण ब्रह्म कार्ये अनुप्रविशति इति स्वयं श्रुत्या एव उक्तत्वात् अयं कल्पः भवितुमर्हति खलु इति चेत् नैवं युक्तम् एकत्वात् ब्रह्मणः। इदानीं कल्पः कः? द्वितीयः कल्पः अन्येन रूपेण इति कल्पः। अन्येन रूपेण इति यदि उच्यते तदानीं ब्रह्मभिन्नं किञ्चित् अन्यं स्यात्, किन्तु ब्रह्मभिन्नम् अन्यत् नास्त्येव। तर्हि अन्यरूपेण प्रविशति इति कथं? नैवं युक्तम् एकत्वात् ब्रह्मणः। मृदात्मनस्तु अनेकत्वात् सावयवत्वाच्च युक्तः घटे मृदः चूर्णात्मनानुप्रवेशः।
दृष्टान्ते तु सम्भवति कुतः? मृदः सावयवत्वात् अनेकात्मकत्वात् धूलीरूपेण वा रजःकणरूपेण वा चूर्णात्मरूपेण वा कथञ्चित् घटे प्रवेशः सम्भवति सावयवत्वात् अनेकात्मकत्वाच्च। मृदात्मनस्तु अनेकत्वात् सावयवत्वाच्च युक्तः घटे मृदः चूर्णात्मनानुप्रवेशः। मृदः चूर्णस्य अप्रविष्टदेशत्वाच्च। किञ्च मृदः अप्रविष्टदेशत्वमपि वर्तते इति कृत्वा, नाम व्याप्यत्वं नाम तत्र व्यापकत्वं नास्ति इति कृत्वा अप्रविष्टदेशवत्वाच्च न तु आत्मनः एकत्वे सति। आत्मनस्तु एवं न सम्भवति। मृदः तु सम्भवति, आत्मनः न सम्भवति। कुतः? आत्मा एकः, आत्मा निरवयवः, आत्मा अनुप्रविष्ट सर्वदेशकालः। तर्हि तस्य कथं सम्भवः? अतः मृदः चूर्णस्य अप्रविष्टदेशवत्वाच्च न तु आत्मनः एकत्वे सति निरवयवत्वात् अप्रविष्टदेश अभावाच्च प्रवेशः नोपपद्यते। कथं तर्हि प्रवेशः स्यात्? तर्हि भवतः अपि मते इदानीम् इदम् उभयोऽपि न सम्भवति इति भवता उच्यते। तर्हि भवतः मतेऽपि इदानीं न सम्भवति खलु कथञ्चिदपि प्रवेशः। तर्हि कथं प्रवेशः उच्यते? श्रुत्या तु उच्यते एव। युक्तश्च प्रवेशः श्रुतत्वात्। निराकर्तुं तु न शक्यते सिद्धान्तिना, ब्रह्म न प्रविशति इति। कुतः? स्वयं श्रुत्या एव उक्तत्वात्। कथञ्चिदपि इदानीं तस्य वाक्यस्य प्रवेशश्रुतेः व्यवस्था कर्तव्या वर्तते। तर्हि भवता कथं व्याख्यायते इति प्रश्नः। तस्य विवरणम् अनन्तरं पश्यामः। ॐ सहना भवतु, सहनौ भुनक्तु, सह वीर्यं करवावहै, तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।